इति उत्तरोत्तरम् अष्टगुणित इति तारतम्येन भवति। अष्टगुणिततारतम्येन तत् आगमेषु च पिशाच यक्षो रक्ष यक्ष गंधर्व इंद्रचंद्र प्रजापति चतुर्मुखानां येषां पार्थिव आप्य तेजस नाभस मानस अहंकारक बौद्ध ऐश्वर्यानि प्रत्येकम् अष्ट अष्टगुणानि उत्तरोत्तरेषां पूर्वपूर्वेश पूर्वपूर्वैः ऐश्वर्यष्टकसहितानि तत्तज्जन्मप्रापकपुण्यप्रदानि प्रपञ्चितानि। किं बहुना व्याघ्रादीनां क्रोधलोभादिना मनुष्यादिहनने पाप्मानुदयो अत्र पिशाच रक्ष यक्ष गंधर्व इत्यादिषु एव नहि किन्तु तिर्यक्षु अपि एवं व्यवस्था वर्तते। येषाम् उत्तरोत्तर पृथिव्यादि पार्थिवम् आरभ्य अष्टगुणितम् उत्तरोत्तरेषां पूर्वैरष्टाष्टकसहितानि तत्तज्जन्मप्रापकपुण्य फलानि प्रपञ्चितानि। किं बहुना व्याघ्रादीनां क्रोधलोभादिनां मनुष्यादिहनने पाप्मानुदयो अपि उक्तरीत्या तत्तज्जातिप्रापक कर्मविशेषकृतापहतपाप्मत्वादि आविर्भाव प्रयुक्त एव। तत्र व्याघ्रादीन आरभ्य और अपहत पाप्मा विजरः विशोकः इत्यादि प्राजापति तत्र अनुत्तर शिव पर्यन्तेषु भुवनेषु पाप्म अनुदयो अपि उक्तरीत्या तिथ्यते। तत्तज्जाति प्रापक कर्म विशेषकृत अपहत पापत्वादि आविर्भाव प्रयुक्त एव। तस्मात् सत्यसंकल्पत्वादि तिरोधानस्यापि परमेश्वरे कार्यं युक्तम्। तत्र आगमे तु त्रिगशास्त्रमते तु परमेश्वर एव स्वात्मानं तिरोधाय आसु योनिषु विहरति, एतान् रूपान् विभरति। किन्तु किंच सर्वम् एतत् तिरोधानं च मलाख्येनाञ्जनेन अनादिनापि सदा एकरूपेण कृतं, किन्तु नयनपटलवत् कालक्रमेण परिणतं प्राप्नुवता। सर्वमेतत् तिरोधानं मलाख्येनाञ्जनेन अनादिनापि सदैक रूपेण न कृतं। मलरूप अंजनेन सदा एक रूपेण न कृतं। तत्क्षणात् अंजनेन तत्सर्वं तिरोभावः न कृतं, किन्तु नयनपटलवत् कालक्रमेण परिणतिं प्राप्नुवता। नयनपटलवत् इति रामचन्द्रमहाभागानां तत्र नयनपटलवत् नेत्र निमीलिते नेत्रे यदा विषेन्द्रियसन्निकर्षयोः विवच्छेदे सति प्रतीतिर्न भवति, तो यत्किमपि घटपटादीनां तत्र तिरोधानं भवति। और ये नयनपटले उन्मिषिते सति उन्मीलिते सति तेषां विषेन्द्रियसन्निकर्षजन्य प्रतीतिर्भवति। तो तद्वत् नयनपटलवत् एव तिरोधानं भवति। एवमेव रामचन्द्रमहाभागेन एवं ज्ञापितम्। भवतां प्रामाण्यमाचार्यत्र मया केवलम् उक्तम्। तत्र उच्यते श्रीमार्गमणिदीपिकाकारेण किंच सर्वम् एतत् तिरोधानं न मलाख्येन अंजनेन अनादिनापि सदैकरूपेण कृतम्। तत्सर्वं तिरोधानं मलाख्य अंजनेन मलादिभिः तिरोधानं न क्रियते। अये तिरोधानं मायीयमलेन इदानीं भिन्नवेद्यप्रदात्वं भवति, कार्मणस्य तिरोधानं भवति, कार्मणमलजन्यस्य तिरोधानं भवति। तत्र तिरोधानमपि येषां मते सदैकरूपेण न कृतं, सदा एकरूपेण न कृतम्, अर्थात् सदा एकरूपेण न कृतम् इत्यनेन तु एकवारम् एव तत्तिरोधानं न भवति इत्येव सूच्यते। किन्तु नयनपटलवत् कालक्रमेण परिणतिं प्राप्नुवता तिरोधानं क्रियते। तथा च तत्तत् कालभव परिणति विशेष विशिष्टेन अंजनेन क्रियमाण आवारग विशेषकृत विशेषवद् अनित्यम् एव।
तत्काल भाव परिणति विशेष विशिष्टेन अंजनेन यदि मलाख्येन अंजनेन तिरोधानं क्रियेत चेत तो तद अनित्यं स्यात्। तिरोधानम् अनित्यं स्यात्। विशेषवत् कृत विशेषवद अनित्यम अपि च तिरोधानं नांजनेनैव कृतं किंतु सर्गदेह काले अपि च तदैव ये अपि च अर्थात ये समुच्चय अपि च तिरोधानम् अंजनेनैव न कृतं तत् अंजनेन अपि कृतम् इत्यपि वंद्या सूच्यते। अंजनेनैव एकलेन अंजनेनैव न कृतम् इति मन्ये अस्य वाक्यार्थः एवं तत्र पदसंगति एवं भवितव्या। अंजनेनैव न कृतं तत्र केवलेन अंजनेनैव न कृतं किन्तु तिरोधानशक्त्या अपि कृतम्। किन्तु सर्गकाले देहद्वयाकारपरिणतया प्रलये सूक्ष्मावस्थां प्राप्तया मायया तत्तद्जात्यायुर्भोगप्रापककर्मभिश्च कृतं चकारेण मायया कृतम्। तंत्र कर्माणि स्वरूपतः एव नित्यानि। माया भी स्थूल सूक्ष्मावस्था विशेष वैशिष्ट्येन स्थूलावस्थायामपि तत्तद्देह विशेष वैशिष्ट्येन च अनित्या इति तन्तदावर्ग विशेष अनित्यत्वकृतं तदा आहित विशेषस्य आवरणस्य अनित्यत्वम् अनिवार्यम् इति तस्य परमेश्वरी कार्यतायां न काचित् अनुपपत्तिः। तस्य तिरोधानस्य अतएव तृतीयाध्याये पराविध्यानात् तु तिरोहितं ततो ह्यस्य बन्धविपर्ययौ इति सूत्रेण जीवस्य सप्तसंकल्पादेः संसारदशायां परमेश्वर संकल्पात् तिरोधाने प्रतिपादिते कथमनादेः तिरोधानस्य परमेश्वराधीनत्वम् इत्याशंका निवृत्तये देहयोगाद् वा स्वोपीति इति सूत्रेण सर्गकाले तदनन्तर सूत्रेण सर्गकाले तत्तद्देहाकार परिणतिं परिणतं परिणत मायाकृतस्य प्रलयकाले सूक्ष्मावस्थ मायाकृतस्य च तिरोधानस्य तिरोधायक विशेषकृत्य विशेषकृत विशेषण नवनवत्या अवश्यं भावो दर्शितः। नवनवत्या तत्र तिरोधान विशेषकृत ये विशेषणः नवनवति तत्र प्रतिक्षणं नूतनं प्रतिभाति। क्षणे क्षणे यन्नवतामुपैति तदैव रूपं रमणीयताया महाकवेरुक्तिः अपि वर्तते। तत्सर्वं तिरोधानशक्त्या मायया भवति। स्वमायाकृत तिरोधानेन तद्भवति। नो चेत् क्षणे क्षणे नवतां यद्भवति तस्य मायिकं कृतकत्वम् इत्येव तावत् सर्वो जनाः प्रत्येयुः। किन्तु तदपि वस्त्राच्छादित घटस्येव न विषयवर्गस्य आच्छादनकृतावरणस्य अग्रे पठ्यतां शिवं मणिजे। जी स्वामिचरण त्रम कस्मिन् पृष्ठे अस्ति स्वामिचरण मम पाण्डुलिप्यां न दृश्यते। द्वादशाधिक एकशततमे द्वादशाधिक एकशततमे पृष्ठे वर्तते। एक द्वादशाधिक एकशततमे पृष्ठे जी स्वामिचरण 112। जी जी स्वामिचरण पठ्यतां कुतः स्वामिचरण? अन्ये तु जीववर्गशेतः वा अन्ये तु जीववर्गस्य स्वस्वानुगुणभोगाद् प्रच्युतिस्थिरो भावस्ततो प्रत्यावनं स्वसंस्कारोचिताद् भोगाद् प्रत्यावः शरीरिणां प्रोक्तं संरक्षणं नाम न्यायेन परिपालनम् इत्यादि ग्रन्थेषु
संरक्षणादिशब्देन प्रसिद्धं तिरोभावनम् इत्याहुः। एतस्मिन् पक्षे तिरोभावस्य अनित्यत्वं सोपपादमेव। तिरोभावशब्दस्य तस्मिन् अर्थे वृत्तिः परं दुरुपपादा अंतर्धाने तिर्यगर्थे तिरम् इत्यव्ययं भवेद् इति नैघण्टुक प्रसिद्धार्थमध्ये कस्यचिद् अर्थस्य अग्रहणात्। अपरे तु प्रलये चेतनाचेतनप्रपञ्चस्य सूक्ष्मावस्थापत्तिस्तिरोभाव इत्याहुः। तस्मिन् पक्षे तिरोभावस्य नित्यत्वं तिरोभावशब्दस्य प्रसिद्धार्थपरत्वं च सूपपादमेव। सूत्रकारस्य तत्र अभिप्रायस्तु दुरुपपादः। सूत्रकारो यान् प्रपञ्चधर्मान् परमेश्वराधीनान् अग्रे व्यवहरति ते जन्माद् इत्यादि शब्देन विवक्षिता इति उपपादनीयम्। अतएव भाष्यान्तर्गृहीतजन्मस्थितिभङ्गव्यतिरेकेण तिरोभावनुग्रहौ अपि अत्र भाष्ये गृहीतौ। पराभिध्यानात्तु तिरोहितं ततो हि अस्य बन्धविपर्ययाविति सूत्रे तिरोभावस्य तन्मूलबन्धसहितस्य बन्धविपर्ययरूपमोक्षस्य च परमेश्वरसङ्कल्पाधीनत्वेन व्यवहारदर्शनात्। न च तत्र तिरोभावः प्रलयकालभव सूक्ष्मावस्थापत्तिरूपः किन्तु अज्ञान सिद्ध संकल्पवत्वाद्यावरण रूप एव। अयं दोषः पूर्वयोरपि पक्षयोः तुल्यः। तस्मात् सूत्रकार विवक्षितस्य तिरोभावस्य अनित्यत्वेन परमेश्वराधीनत्वं प्रागुक्तप्रकारेणैव उपपादनीयम्। ननु स्थितिः कथं परमेश्वरकार्येषु परिगण्यते? दृष्टं यावन्न संहरति तावत् तस्य स्थिते स्वत एव सिद्धेः। यदि हि संहर्तान्यः प्रसक्तः स्यात् तदा संहारे प्रवृत्तस्य तस्य निवारणं कार्यमिति राज्यस्थितौ राज्ञ इव प्रपञ्चस्थितौ ईश्वरस्य अपेक्षा स्यात्। परमेश्वरः स्वयं यावन्न सिञ्जिहीर्षति तावत् तस्य नान्यो नाशकः प्रसज्यते। संजिहीर्षा किम्? तत्र संहारस्य इच्छा। जी। सत्यं घटादिस्थितौ कुलालादिकर्तृपेक्षाभावेऽपि नहीं अत्र तिरोधानकृत्यं सर्वादो तिरोधानकृत्यस्य मीमांसा जाता। जी। तदनन्तरं तिरोधानं ये अनेन स्वीकृतं वादिना यत् तिरोधानं परमेश्वरकृत्यमपि मायया अभिभवति और प्रपञ्चे भवति। तिरोधानं तो एकान्ततः तद् न भवति। इदानीं वादिना कथ्यते, वादिना आशङ्क्यते ननु स्थितिः कथं परमेश्वरकार्येषु परिगण्यते। जी। स्थितिविषये किं वक्तव्यं भवता? शिष्टं यावत् न संहरति तावत् तस्य स्थितिः स्वत एव सिद्धेः। किं नाम सृष्टिः? यावत् संहारः न भवति तावत् स्थितिरेव भवति। जी। तो यदि संहर्ता अन्यः प्रसक्तः, जी। यदि संहर्ता अन्यः कश्चित् स्यात् तो तत्र संहारे प्रवृत्तस्य तस्य निरावरणं कार्यम्। जी। यथा राज्यस्थितौ राज्ञ इव प्रपञ्चस्थितौ ईश्वरः। यथा तत्र राज्ञे स्थितः यथा राज्ये राजा भवति कर्तुम् अकर्तुम् अन्यथा कर्तुम्। जी। तथैव प्रपञ्चे स्थितः ईश्वरः एव सञ्जिहीर्षति। स एव संहारं करोति। यावत् न संहरते तावत् भवति स्थितिः। तावत् स्थितिः। अत्र सञ्जिहीर्षा नाम स्वतन्त्रः कर्ता। हर्तुमपि स्वतन्त्रः परमेश्वरः। जी। त्रिदेवानाम् तत्र किं वर्तते, एक सौन्दर्यलहर्यां श्लोकः वर्तते, क्षणचलितयोर्भ्रूलतिकयोः। जी। क्षणचलितयोर्भ्रूलतिकयोः प्रतिविज्ञा हृदयेऽपि वर्तते इति स्वतन्त्रा विश्वसिद्धिहेतुः। जी। स्वातन्त्र्यं किं? स्वतन्त्रः कर्ता। जी। पञ्चकृत्येषु स्वातन्त्र्यं भगवत्या भवति। पञ्चकृत्यविधायेषु पञ्चदेवेषु ब्रह्मादीनां
तत्र स्वातन्त्र्यं नास्ति। एतेषां पारतन्त्र्यम् एव तावत् वर्तते। जी जगत्सूते धाता हरिरवति रुद्रक्षपयति तिरस्कुरुन्नेतत् स्वयंवपुरीश स्थिरयति तदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामानं रक्षणचरितयोर् भ्रूलतिकयोः। भ्रूलतिक भगवत्या प्रेरिता संजिगीर्षा स्वातन्त्र्येण एतेषां न भवति। जी तदैव अत्र निवार्यते। रुद्रः यदि स्वतन्त्रः असङ्गरता स्यात्, ब्रह्मा वा स्वतन्त्रः कर्ता स्यात्, विष्णुर्वा स्वतन्त्रः पालकः स्यात्, तर्हि भवताम् एवं विधा आक्षेपः सत्यं। किन्तु अत्र परमेश्वरः स्वयं यावत् न सञ्जीहीर्षति तावत् तस्य नान्यो नाशकः प्रसज्यते। तो नान्यो नाशकः प्रसज्यते इत्यत्र सत्यं घटादिस्थितौ कुलालादिकर्तृपेक्षा भावेपि मृदादि उपादानापेक्षा अस्त्येव। घटेन माया कुलालकर्ता यद्यपि अपेक्षते, कुलालः किं भवति? उपादान निमित्तकारणः कुलालः, हरिः अपि उपादानकारणं मृत्तिका इत्यादीनि अपेक्षन्ते। जी समझ तो कर्तृपेक्षा भावी परमेश्वरः प्रपञ्चस्य उपादानम् इति प्रपञ्चस्थितौ तदपेक्षा केन वार्यते? जी तदसङ्कल्पापेक्षाम् अपि उपपादयामः। तो परमेश्वरः उपादानकारणं रोमनं स्वीकृतं, तो परमेश्वरस्य उपादानकारणत्वम् अस्माभिः न निवार्यते। जी किन्तु परमेश्वरस्य इच्छा यदि नारायण नारायण परमेश्वरः प्रपञ्चस्य उपादानं, तो प्रपञ्चस्थितौ तदपेक्षा प्रपञ्चस्य अपेक्षा केन वा निवार्यते? केन वा वार्यते प्रपञ्चस्थितौ तदपेक्षा प्रपञ्चे स्थितस्य परमेश्वरस्य अपेक्षा अपि अनिवार्या। तत्सङ्कल्पापेक्षाम् अपि उपपादयामः। परमेश्वरस्य सङ्कल्पापेक्षाम् उपपादयामः। परमेश्वरस्य स्वातन्त्र्यशक्तिः वर्तते, परमेश्वर विना भावभूता, तस्याः एव अपेक्षाम् अपि उपपादयामः, साधयामः। समानकाल जन्मनो अल्पाधिककालावस्थायितव्य लक्षणम् अस्ति स्थितिवैषम्यम्। समानकाल जन्मनोः अवस्थायित्वलक्षणम् अस्ति स्थितिवैषम्यम्। जी जन्मनः अवस्थायित्व लक्षणम् अस्ति स्थितौ तत्र किं वैषम्यं? समानकाल जन्मः संकल्प समकालिकम् एव। स भूरित्यग्रे व्याहरत तेन भवनकर्ता भवनस्य भवनक्रियायाः कर्ता अभूत् परमेश्वरः। नित्यसङ्कल्पत्वात् तत्र ये केवलम् अविद्याशौल ब्रह्मणो व्यक्तं वेत्तात्मानं महतो अहङ्कार अहङ्कारात् पतितन्मात्रे इत्यादि क्रमः कालसापेक्षः नास्ति। जी एकमुष्टं वै सङ्कल्पः भवति। यथा यदि घटादिनिर्माणे सङ्कल्पाक्षं मृत् इत्यादिक उपमर्दनं भवति, तदनन्तरं तत्र चक्रस्य चालनं दण्डादिभिः निमित्तेन भवति। तत्र बहिरन्तः करादिव्यापारे हस्तव्यापारेण कुम्भः निर्मीयते, तत् एकमुष्टं तत्क्षणात् एव कुम्भः न निर्मीयते। सत्यम किन्तु परमेश्वरस्य सङ्कल्प सः भुव एव सृष्टिः जायते। कथं जायते? ततो हि कालस्यपि प्रपञ्चान्तरवर्तित्वात्। जी सृष्टिः कालसापेक्षा भवति, देशसापेक्षा भवति, वस्तुसापेक्षा भवति। तो सा सृष्टिः क्रमशः न भवति। क्रमः कालक्रमः तत्र नास्ति। कालः इदानीं नैव समुत्पन्नः, जी पूर्वापर्यः नास्ति पौर्वापर्यं नास्ति। तो तर्हि एव अत्र प्रोक्तं स्थितिवैषम्यं स्थितिकाले। अच्छा, तो तत्र स्थिति इत्यस्य दीर्घकालावस्थायित्वं। सृष्टेः समानकाल जन्म इति समानकालिकम्। अचेतनयोस्तु यत्तदिदं स्थितिहेतु अदृष्टवैषम्यं वैषम्यकृतं वाच्यम्। तो जी स्थितिः इत्यस्मिन् यत् कालवैषम्यं भवति, सृष्टौ तत्क्षणात् भवति। स्थितिः दीर्घकालस्थायित्वं यद् भवति,
तत् केन निमित्तेन भवति, केन हेतुना भवति, तत् उच्यते दृष्ट अदृष्टकृतवैषम्यम् इति वाच्यम्। अदृष्ट जी अदृष्टकृतम् अदृष्टप्रारब्ध समष्टिप्राणिनां मीमांसकानां मते तु प्राणिनां प्रारब्धेनैव एवं सर्वं स्थिति इत्यादीनि भवन्ति। जी तत्र चेतनयोः स्थितिवैषम्यं स्वस्वादृष्टवैषम्यकृतम्। जी। चेतनयोः स्थितिवैषम्यं स्व अदृष्ट वैषम्य स्वस्वादृष्टवैषम्यकृतम्। जी प्रतिस्विकं प्रतिजीवं तत्र अदृष्टं पृथक् पृथक् भवति, जी किन्तु अचेतनयोस्तु तद्भोक्तृदृष्टवैषम्यकृतम् इति विशेषः। येषां चैतनानां यत् भोक्तृदृष्टवैषम्यं यद्भवति अचेतनानां तदत्र विशेषः। तददृष्टद्वयं चेतनानाम् अदृष्टम और अचिन्तनानाम् अचेतनानां तज्जन्य कार्यगत अल्पाधिक कालावस्थानाम् अभिसन्धिमत् परमेश्वर प्रेरणाधीन कर्मानुष्ठान प्रभवम् इति सिद्ध एव तयोरल्पाधिक कालावस्थिते परमेश्वर संकल्पापेक्षा। अर्थात ये अस्य परमेश्वर संकल्पः येषाम् अस्यैव संकल्पस्य एव पूर्ववृत्तत्वम् अत्र वर्तते। सृष्ट्यादीनां पूर्ववर्तित्वं परमेश्वर संकल्पस्यैव। अच्छा जातं तददृष्टद्वारा अदृष्टद्वयं तज्जन्यकार्यगत अल्पाधिककालावस्थानाम् अवस्थान अभिसन्धिमत परमेश्वर प्रेरणाधीनक क्रमानुष्ठान प्रभवम् इति सिद्धैव। किंच जन्मवतः प्रपञ्चस्य यावदनाशं स्थितिरुह्यमान जलकुम्भस्य स्थितिः देवदत्तस्यैव परमेश्वरस्य धारणव्यापारम् अपेक्षते। जन्मवतः प्रपञ्चस्य यावद्नाशं तावद्भवति स्थितिः। उपरि प्रोक्तम् अनेन। जी ननु स्थितिः कथं परमेश्वरकार्येषु गण्यते। हम्म, यथा परमेश्वरस्य जगत्कर्तृत्वं प्रसिद्धं घटादीनां कुलालादिवत्, जी किन्तु परमेश्वरस्य स्थिति नाम कृत्यं तु भवति एव न। जी और तो अत्र यावत् नाशः यावत् संखारः तावत् भवति स्थितिरेव। यावन्न नाशः तावत् स्थितिर्भवति। जी तर्ह्येव अस्माकं भाष्ये भगवता प्रोक्तं स भगवान् सृष्ट्वेदं जगत् तस्य च स्थितिं चिकीर्षुः। जी तो स्थितिः कश्चित् कृत्यं नास्ति, चिकीर्षा एव तत्र भवति, स्थितिः नाम कृत्यं न भवति इति अस्य वादिना अपि एवमेव आक्षिप्तम्। जी समझ किञ्च जन्मवतः प्रपञ्चस्य यावन्नाशं स्थितिः ऊह्यमानजलकुम्भस्य स्थितिर्देवदत्तस्यैव देवदत्तस्य इव परमेश्वरस्य धारणव्यापारम् अपेक्षते। तो जन्मवतः प्रपञ्चस्य यावत् नाशः न भवति तावत् ऊह्यमानं देवदत्तः नाम कश्चित् जलकुम्भं वहति। जी तो परमेश्वरस्य यथा देवदत्तः जलकुम्भं वहति, क्वचित् स्थानात् अन्यत्र स्थानात् स्थानान्तरं प्रापयति, तावत् स वहति एव तज्जलकुम्भं। तद्वत् परमेश्वरः नाशपर्यन्तं यावत् प्रपञ्चस्य यावत् नाशं तावत् सः परमेश्वरस्य धारणव्यापारं निवेशे। तो अत्र स्थितिः और धारणा इत्यनयोः कश्चित् जी बहुभेदस्तु नास्ति। स्थितिः भवति स्था धातुः, कि स्था इत्यस्मात् स्थितिर्भवति न वा। जी समझ रहे हैं और धारणा ध्येय धारणे धारणार्थक धातुः वर्तते। जी तो स्थितिकृत्यम् अत्र किं मीमांसा किं भवति, स्थितिकृत्यं भवति न वा। यावत् नाशः न भवति तावद्वस्तोः स्थितिः तावद्भवति। तो जी स्थितिः परमेश्वरस्य द्वितीयं कृत्यं यद् मन्यते तो तस्य का आवश्यकता। जी तत्र धारणति व्यापारः अंतराले अंतरागतः धारणव्यापारम् अपेक्षते। स च व्यापारो जन्मवत्तिदं यावन्नाशम् इत्थं तिष्ठतु इति आज्ञारूपस्तस्य संकल्प एव। जी
परमेश्वरस्य संकल्प एव तत्र यथा कथञ्चित् तिष्ठतु एव नहि। जी हरियो भगवता किं प्रोक्तं भाष्यकारेण भगवता सृष्ट्वेदं जगत् तस्य च स्थितिं चिकीर्षुः धर्मं ग्राहयामास वेदोक्तम्। जी वैदोक्तुं धर्मं आचरन्नेव जगतः स्थितिर्भविष्यति। इहापि परमेश्वरस्य तिष्ठतु इति आज्ञारूप यावन्नाशं तावत् तावत् जगतः स्थितिः यथा कथञ्चित् स्यात् इति नास्ति। इति व्यवहारः इति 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 स्थितिः स्यात् चेत् तत्र तु परमेश्वरव्यापारस्य न कापि आवश्यकता। यावत् सञ्जीह किन्तु यावत् स्थितिः तावत् एवं स्थितिः एवं विधा स्यात् इति अत्र परमेश्वरस्य संकल्पः जी अनुगतम्। दैव परमेश्वर संकल्पः स्थितिः स्यात् इति विश्वबलं स्थितिर्भविष्यति यदि नाशः न भवति तर्हि स्थितिर्भवति किन्तु एवं स्थितिः स्यात् एवं विधा स्थितिः स्यात् इत्यत्र परमेश्वरस्य आज्ञारूपः तस्य संकल्प एव। एतस्यैव अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतः तिष्ठतः द्यावा पृथिव्यो विधृते तिष्ठतः इत्यादि श्रुति। तत्र अक्षर इति पदेन अस्माकं भाष्ये तु अक्षर इति पदेन ब्रह्म एव तावत् स्वीक्रियते। अक्षर इति प्रणवः केषाञ्चित् ते शब्दब्रह्म अक्षर एव तावत् तत्र क्रियते। किन्तु अस्ति येषां शैवागमिकानां मतेन जाने कीदृशो वर्तते यतो येषाम् अस्मिन् सर्वाधिकाः विडम्बनाः किं वर्तते जी अस्मिन् श्रीकण्ठभाष्ये और तस्योपरि टिप्पण्यां यतो हि येषाम् उपनिषदभाष्यं न उपलभ्यते केवलं श्वेताश्वतरश्रुतिः वर्तते। मूले मूल उपनिषद मंत्राणि तत्र उक्तं भगवता भाष्यकारेण उपनिषद मंत्र पुष्पाणां किं वर्तते ये सृग्वत् मालावत् माला भवति ब्रह्मसूत्रम्। अत्र ब्रह्मसूत्रे उपनिषद मंत्ररूप पुष्पाणि निगुम्भितानि सन्ति। जी स्वामी तो तत्र मालारूप पुष्पाणां निगुम्भनम् अत्र केचित्सु स्थलेषु न भवति। मन्ये येषामपि केचन ग्रन्थाः शैवार्थपरा ग्रन्थाः अभविष्यन् जी इदानीं नैव उपलभ्यन्ते। तत्र एतस्यैव अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतौ तिष्ठतः इत्यस्य मन्त्रस्य अर्थः अस्मद्रीत्या तु अक्षरः परब्रह्म एव। जी स्वामी शब्द ब्रह्म अक्षरमंबरांतर सा च प्रशासनात् इति सूत्रयोः तथैव प्रतिपादयिष्यमाणत्वात् च। जी ब्रह्मसूत्रे और उपनिषद वाक्ये एवं एव प्रतिपादितं यत् यावन्नाशम् इत्थं तिष्ठतु इति आज्ञा एव परमेश्वरस्य स्थितिकृत्यं। तच्च स्थिति केवलं अन्यस्यैव स्थितिः स्वयं भविष्यति इति नहि परमेश्वरेण यथा स्थितिं चिकीर्षुः अस्माकं भाष्यकारेण भगवता प्रोक्तं तस्य च जगत् किं किं वर्तते सृष्ट्वेदं जगत् तस्य च स्थितिं चिकीर्षुः। स्थितिः कथं चिकीर्षति परमेश्वराज्ञया। यथा कथञ्चित् नहीं तो रौद्राणाम् औपसर्गिकानाम् अपि स्थितिः हेतुत्वं स्यात् तो तेषां स्वरसतोपि तेषाम् अयत्नेनैव स्वस्य व्यापारेषु प्रवृत्तानां यदि स्थितिः स्यात् तो तर्हि संहारः तिरोधान इति येषां निग्रहः न सिद्ध्यति। अत एव परमेश्वराज्ञा एव अत्र परमेश्वराज्ञा धर्म एव तावत्। धर्मं ग्राहयामास वेदोक्तम् इति गीताभाष्ये लिखितम्। जी अत्र तु सा च प्रशासनादिति केचित्तु गतचेतन प्रपंचान्तरगतचेतन अचेतन पदार्थानां परमेश्वर नियुक्त स्वस्वकार्यकरणे करणने स्वस्वकार्यकरणे मर्यादायाम् अवस्थिति स्थितिराहुः। साप्यत्र स्थिति शब्देन संग्राह्य एव।
जी यदि परमेश्वर संकल्पः जगतः स्थितिः भवतु नाम तो यथा कथञ्चित् यदि किमपि कोऽपि किमपि न कुर्यात् यथा मीमांसकानां मतेन कदाचिदनीश्वरं जगत् जगत्कर्ता सृष्टिः जगत्कर्ता ईश्वरः ईश्वरस्य कल्पना अनावश्यकम् जी तो यथा कथञ्चित् सृष्टमपि जगत् जगतः स्थितिः तेषां मतेन सिद्ध्यति सिद्ध्यति वा महाभाग कदाचिदनी आचार्य प्राणी अपूर्वादेव तत्सर्वं सिद्ध्यति। हाँ हाँ अच्छा। स्थितिः जी जगतः येषाम् अदृष्टात् प्राणिनाम् अपूर्वात् स्थितिः मीमांसकानां मते सिद्ध्यति एतस्यैव अक्षरस्य प्रशासने गार्गी प्राचो वन्या नद्यः संयन्तेषु एतेभ्यः पर्वतेभ्यो प्रतीच्यो वन्यायां दिशाम् अन्वेति एतस्यैव अक्षरस्य प्रशासने गार्गी ददतो मनुष्याः प्रशंसन्ति यजमानं देवा दर्वी पितरो अनुवायत्ताः अत्र परमेश्वरस्य आज्ञा एव स्थिरीकृत्ये प्रधानभूता परमेश्वराज्ञा एव स्थिरीकृत्ये प्रधानभूता तस्य उदाहरणानि अस्यैव उपोद्बलकत्वेन स्वयं स्थितिः न भवति स्वयं स्थितिः स्यात् चेत् परमेश्वराज्ञा एवं विधा स्थितिः स्यात् इति नियमयितुं न शक्यते अत एव अस्य उपोद्बलकत्वेन तत्र स्थितिः धारणा एव स्थितिः धारणा भवति तत्र स्थितिरेव धारणा भवति तत्र देवदत्तदृष्टान्तेन धारणायाः तत्र यावत् देवदत्तः जलम् आनिनिषुः देवदत्तः यथा कुम्भं हस्तेन आवहति तथैव परमेश्वरः संहारपर्यन्तं स्थितिं करोति तत्र धारणा एव स्थितिः तस्य धारणा भवति ये धर्म और धारणा इत्यनयोः एका एव धातुः वर्तते पृथक् पृथक् रामसलाई कुम्भस्य तत्र धारणा धारयति एकैव धातुरस्ति स्वामिपादः एका एव धातुः वर्तते धारणायाम् अपि और धारणायाम् अपि एका एव धातुः वर्तते और धर्म इत्यस्मिन् तत्र धारणात् धर्म इत्याहुः जी धारणात् धर्म इत्याहुः जी अमरकोशे अस्ति अमरकोशे धार्यते जनैः इति धर्मः धारयति जनान् इति वा धर्मः उभयपदी जी तो अत्र अस्यैव उपोद्बलकत्वेन एतस्यैव अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतः तिष्ठतः एतस्यैव अक्षरस्य प्रशासने गार्गी प्राचो अन्या नद्यः सन्दन्ते एतेभ्यः पर्वतेभ्यो प्रतीचो अन्या यां यां च दिशम् अन्वेति एका नदी कुतस्मात् उद्भूता कस्मिन् समुद्रे क्व प्रविलीयते इति केन निर्धारितं तत् अनेनैव अक्षरेण निर्धारितम् तस्य वा अक्षरस्य प्रसादने गार्गी ददतो मनुष्याः प्रशंसन्ति यजमानं देवाः दर्वी पितरो अन्यायत्ताः तो ददतो मनुष्याः ये दानादिकं ये दानं कुर्वन्ति ते दातारः प्रशस्यन्ते तत् कथं प्रशस्यन्ते प्रायशः तु ये यैः दीयते ते केदखिन्ना भवन्ति ते तु विपन्ना जायन्ते यैः सङ्कलायते ते आढ्या भवन्ति ते प्रभृष्टाः किन्तत्र दीयमानाः ते श्रद्धान्विताः ददन् ददत् ददन् ददतः मनुष्याः प्रशस्यन्ते तो एवं तच्च परमेश्वरस्य आज्ञया एव भवति भीषास्माद् वातः पवति बीजोदेति सूर्येत्यादि श्रुतेः पूर्वं पुराणवायुसंज्ञदादिगतनियोगाध्यायवचनवृन्दाश्च परातु तच्छ्रुतेः अन्तर्याम्यधिदैवादि इति अधिकरणयोः सर्वेष्वपि सर्वस्वापु सर्वस्यापि चेतनाचेतनव्यापारस्य परमेश्वरप्रेरणाधीनत्वस्य व्यवस्थापयिष्यमाणत्वात् च ये अग्रे व्यवस्थापयिष्यति तस्मात् सौत्रेण जन्मादिशब्देन परमेश्वरकर्तृकं जन्मादिप्रपञ्चधर्मप्रपञ्चकं ग्राह्यम् इति युक्तमेव
सूत्रे जन्माद्यस्य यतः अस्मिन् यत् परमेश्वर कर्तृकं जन्मादि जन्म स्थिति लय तिरोधान तिरोभाव अनुग्रह एतेषां एतेषां प्रपंच धर्म पंचकं ग्राह्यम् इति युक्तम्। ये प्रपंच धर्म पंचकं कथं भवति? तटस्थ लक्षणाय। जी। तत्र महार्धमञ्जर्यां किं वर्तते? विश्वोन्मेषदशायां देशिकवर्गस्य यावान् प्रसरः कलिलावस्थायां देशिकवर्यस्य यावान् प्रसरः विश्वोन्मेषदशायामपि तावान् भवति। प्रपञ्चे सति असति वा परमेश्वरस्य ऐश्वर्ये संकोचः न भवति। जी। तथापि अतएव प्रोक्तं प्रपंच धर्म पंचकं ग्राह्यम। जन्मादि प्रपंच धर्म प्रपंचे सति एव सृष्टे प्रपंचे सति एव अत्र यस्य उत्पत्ति स्थिति लय इत्यादीनि संभवन् इति युक्तमेव। एकवचनं जन्मादीनां समुपायोपलक्षणं। तत्र किं जातौ एकवचनम् इति सूत्रं वर्तते। जातौ एकवचनं सूत्रमेव तावत् क्वचित् सूत्रं वर्तते। जी, एक जातो वचनं जात्याख्यायाम् एकत्वं बहुवचनं न तिष्ठति। तो तत्र जन्माद्यस्य यतः एक वचनं स्वाभाविकं जातौ जाते एकत्वात् बहुवचनं शास्त्रकल्पितम्। एकवचनं जन्मादीनां समुदायोपलक्षणं न हि तु एकैकम् इति ज्ञापनार्थम्। न तु एकैकम् इति ज्ञापनार्थम् एकस्मिन् सूत्रे जन्म द्वितीये स्थिति द्वितीये लयः इत्यादि अत्र नास्ति। तत्र एकवचनं जन्मादीनां समुदायोपलक्षणं पञ्चानां ग्रहणं भवति। जन्मादीति पदेन पञ्चानामेव ग्रहणम्। येषां पक्षे पञ्चानाम् अस्मदादीनां पक्षे त्रयाणां ग्रहणं भवति। यद्यपि एकैकम् अपि लक्षणं भवितुमर्हति अनतिप्रसङ्गात्। यद्यपि यदि कश्चित् तर्केण एवं साधयेत् तो एकैकम् अपि लक्षणं भवितुम् अर्हति। जी। जन्मादि तत्र एवं व्यवस्था जन्माद्यस्य यतः तत्र केवलं जन्मादिग्रहणं। द्वितीयं किं वदति? जन्माद्यस्य यतः तत्तु समन्वयात्। समन्वय इत्यत्र समन्वय इत्यस्मिन् स्थितिः। तृतीयं किं? शास्त्रयोनित्वात्। शास्त्रयोनित्वं। चतुर्थः किं? चतुर्थः जन्माद्यस्य यतः शास्त्रयोनित्वात् तत्तु समन्वयात् ईक्षतेर्नाशक्तो। ईक्षतेर्नाशक्तो। तो यदि एवमपि शक्यते औत्रेण जन्मादि शब्देन परमेश्वरकर्तृकं प्रपञ्चं ग्राह्यम् इति एकवचनं जन्मादिन यद्यपि एकैकम् अपि लक्षणं भवितुम् अर्हति अनतिप्रसङ्गात्। तो तत्र जगद्वाचित्वात् इत्यादि अधिकरणे श्रुतिजन्ममात्रकारणत्वस्य अक्षराम्बरान्तरधिः इत्यधिकरणे स्थितिकारणत्वमात्रस्य अत्ताचराचरग्रहणात् इत्यादि अधिकरणे प्रलयकारणं कारणत्वं मात्रस्य तन्निष्ठस्य मोक्षोपदेशादि सूत्रे मोक्षकारणं मात्रत्वात् च मात्रस्य च ब्रह्मलिङ्गतया उपन्यासात् च अस्मिन् एकैकरीत्या यद् मया या रीत्या प्रोक्तं तदत्र न स्वीकृतं। तथापि सूत्रान्तरेभ्यः यद् जगद्वाचित्वात् इत्यनेन अक्षराम्बरधते इत्यनेन स्थितिः अत्ताचराचरग्रहणात् इत्यनेन संहारः तन्निष्ठस्य मोक्षोपदेतात् इत्यनेन अनुग्रहः तिरोभावः अनुग्रहः च। तिरोभावः स्थित्यादिकृत्यानां तिरोः सूत्रे मोक्षकारणत्वमात्रस्य च ब्रह्मलिङ्गतया उपन्यासात्। तो एवम् एकैकस्य अपि कृत्यस्य पृथक् पृथक् निर्देशः भवितुमर्हति। किन्तु तत्र किं भवति? अनतिप्रसङ्गात्। तत्र अतिप्रसङ्गः न भविष्यति। संप्रदायभेद गुरुक्रमभेदेन येषां मते सम्पूर्णे ब्रह्मसूत्रे पृथक् पृथक् एव जन्मादीनां निरूपणं वर्तते तेषां मतम् अपि समीचीनम् एव। सूत्रे मोक्षकारण तेषां मते मतम् अपि समीचीनं तेषां मतेपि अति प्रसङ्गदोषः न आयाति। तथापि जन्मादीनाम् अन्यतमकारणत्वस्य लक्षणतया उक्तौ तदितरकारणवस्तु अन्तरसत्प्रसङ्गया
लक्षणीयस्य ब्रह्मणो निर्तिशयं बृहत्वं न सिद्ध्येत। तो एवं सिद्धि तो जायते। तो यथा कथंचित् किं घटं छित्त्वा पटं भित्त्वा घटं भित्त्वा पटं छित्त्वा कृत्वा रासवरोहणम्। ये आवणकं किं वर्तते? एक आवणकम् अस्ति प्रसिद्धं। घटं भित्त्वा पटं छित्त्वा कृत्वा रासवरोहणम्। ये सर्वान्ते वर्तते लोके प्रसिद्धो भव। तो यथा कथंचित् घटं छित्त्वा पटं भित्त्वा कृत्वा रासवरोहणम् इत्यपि इति कृत्वापि यदि जन्मादीनां पृथक् पृथक् निर्देशः अस्मिन् शास्त्रे वर्तते। आदि शिवमणि जी सन्ति। जी जी स्वामी। न सम्पूर्णं न स्मर्यते। घटं भित्त्वा पटं छित्त्वा कृत्वा रासवरोहणम्। जी स्मर्यते स्वामी। तो अनया रीत्या यत्किमपि कृत्वा यथा कथंचित् वरं साधयेत्, किन्तु तत्र तथापि जन्मादीनाम् अन्यतमकारणत्वस्य तल्लक्षणतया उक्तौ तदितरकारणवस्त्वन्तरसत्त्वशङ्कया लक्षणीयस्य ब्रह्मणो निरतिशयत्वं ब्रह्मत्वं न सिद्ध्येत। तो ये पृथक् पृथक् सूत्रेषु सर्वान् आहत्य घटम घटं घटम भित्त्वा घटम विन्द्यात् पटम छिन्द्यात् कुर्याद् रासवरोहणम येन केन प्रकारेण प्रसिद्धः पुरुषो भवेत्। ये अत्र क्वचित् पाठभेदः वर्तते। घटं छिन्द्यात् घटं भित्त्वा पटं छित्त्वा कृत्वा रासवरोहणम्। जी घटम विन्द्यात् पटम छिन्द्यात् कुर्याद् रासवरोहणम येन केन प्रकारेण येन प्रसिद्धः केन प्रकारेण लोके प्रसिद्धो भव। प्रसिद्धः पुरुषो भवेत्। प्रसिद्धः पुरुषो भवेत्। जी तो अनया रीत्यापि यदि पृथक् पृथक् सूत्रान् आहत्य जन्मादीनां पृथक् पृथक् सिद्धिर्भवति, तो तर्हि वरम् एवं भूयात्, किन्तु तत्र ब्रह्मशब्दस्य निष्पत्तिर्न भवति। लक्षणानि न घटन्ति। लक्षणीयस्य ब्रह्मणो निरतिशयत्वम् अब्रह्मत्वं न सिद्ध्यति। अतः तद्ब्रह्मेति शेषाध्याहार लक्षण लक्ष्य परब्रह्म शब्द समर्पित निर्तिशय ब्रह्मत्व रूपलक्षाकार विपरीत अब्रह्मत्व शंका व्यवच्छेदेन सप्रयोजनम समुदायस्य लक्षणीकरणम्। एवं कृते सति अपि जन्माद्यस्य एकैकम् अपि लक्षणं यद्यपि भवितुम् अर्हन्ति, तथापि तत्र कस्य एवं जगज्जन्मादि हेतुत्वम् इति पृष्टे सति तत्र ब्रह्म इति वक्तुं न शक्यते। ब्रह्मत्वे बाधा आयाति, यद्वा निर्दिशयत्वे बाधा आयाति। निर्दिशयत्वं ब्रह्मत्वं तत्र न सिद्ध्यतः। अच्छा, ये ब्रह्मणो निर्तिशयं ब्रह्मत्वं न सिद्ध्येत। निर्तिशयं ब्रह्मत्वं न सिद्ध्येत इति समीचीनं, न सिद्ध्यतः इति वा समीचीनम्? तो मन्ये नकार इति स्थाने चकारः इति पाठभेदः भविष्यति। न सिद्ध्येत इत्येव स्यात् आचार्य। न सिद्ध्येत। ब्रह्मणो निर्तिशयं ब्रह्मत्वं च न सिद्ध्येत। न सिद्ध्येत। अतः तद्ब्रह्मेति शेषाध्यार शेषाध्याहार लब्ध लक्ष्य पर ब्रह्म शब्द समर्पित निरतिशय ब्रह्मत्व रूप लक्ष्याकार विपरीत विपरीत अब्रह्मत्व शंका व्यवच्छेदेन सप्रयोजनं समुदायस्य लक्षणीकरणम्। एवं जन्मादि समुदायस्य लक्षणत्वम् अभिप्रेत्य एव यतो वा इत्यादि लक्षणवाक्ये तद्ब्रह्मेति सकृत लक्ष्य निर्देशः कृतः। तद्विजिज्ञासस्व तद्ब्रह्म ब्रह्म जानीयात् इत्यादिवत् तत्र श्रुत्यन्तर अस्य निर्देशः कृतम्। जी तत्प्रदर्शितं पठ्यताम्। तत्प्रदर्शितं कारणत्वं ब्रह्मलक्षणं सिद्धं
सिद्धं कृत्वा तेन प्रसिद्धसृज्य भावेन्द्रादि व्यावृत्या मंत्रार्थवादादि प्रसिद्ध महिम सकल देवता मध्ये किम देवतारूपं ब्रह्म इति संशय निवृत्तौ अपि श्रुत्यंतर श्रुत जगत कारण भाव हरिहरादि मध्ये किम देवतारूपम् इति संशया निवृत्तेः। स्पष्टं जातम्। जी स्वामिचरणः। तथा संशय तथा संशयानानां ब्रह्मास्तित्वमात्रं जानतां केषाञ्चित् विमर्शप्रदर्शके ब्रह्मवादिनो वदन्ति इति उपक्रम्य प्रवृत्ते किं कारणं ब्रह्म कुतः स्म जाता जीवाम केन क्व च सम्प्रतिष्ठा अधितिष्ठाः केन सुखेतरेषु वर्तामहे ब्रह्मविदो व्यवस्था इति मन्त्रे किं कारणं ब्रह्म इति विमर्शवाक्येन सामान्यतः प्रदर्शितं कारणत्वं तत् प्रपञ्च परैः पञ्चभिर्वाक्यैः पञ्चकृत्यकारितारूपत्वेन विवृतम्। तत्र हि कुतस्म जाता इत्यादिभिः त्रिभिर्वाक्यैः जन्मस्थितिप्रलयकारित्वम् उच्यते इति स्पष्टम्। ये वाक्यं श्वेताश्वतरश्रुतिः वर्तते। जी स्वामिचरणः। श्वेताश्वतरश्रुतिः वर्तते, अत्र ब्रह्मवादिनो वदन्ति। जी तत्र हि जी अग्रे पठामि स्वामिचरणः। आमामाम्। केन अधिष्ठाताः सुखेतरेषु वर्तामः इति वाक्येन बन्धकारित्वम् उच्यते। सुखेतरेषु इत्यस्य द्वन्द्वसमासेन सुख दुःखात्मकेषु इति अर्थपरतया पञ्चमी पुरुषेण वैषयिकसुखस्यापि दुःखपक्षे निक्षेपात् केवल रूपेषु इत्यर्थपरतया वा तथा भूतेषु जन्मप्रवाहेषु इत्यत्र पर्यवसानम्। ब्रह्मविदो व्यवस्था इत्यनेन केन इति पदानुसंगवता बन्धनिवृत्तिकारित्वम् उच्यते। ब्रह्मविदः ब्रह्मस्वरूपनिर्धारणपूर्वकृत साक्षात्कारवतः पुरुषस्य व्यवस्था सकल दुःखनिवृत्तिपूर्वक निरतिशयानन्दप्राप्तिलक्षणा विशिष्टावस्था तस्य केवलं सुखमेव न तु कदाचिदपि दुःखमिति व्यवस्था वा ब्रह्मज्ञानफलात् कर्मफलात् इव कदाचिदशि प्रच्युतिर्न अस्ति इति एवं भूता मर्यादा वा केन कारणभूतेन पुरुषधौरेण कृता इति तदर्थः। ननु लक्षणं लक्ष्यस्य एतावता अस्मिन् किं कारणं ब्रह्म कुतो स्म जाता येनाधिष्ठिता सुखेतरे वर्तामः इति श्लोकेषु अस्मिन् पञ्चकृत्य कारित्वम् अत्र सूचितम् इत्येव अत्र प्रतिपादितम्। अत्र शङ्का क्रियते ननु लक्षणं लक्ष्येतरभेदसाधने शब्दविशेषवाच्यत्वसाधने वा हेतुतयो उपयुज्यते। लक्षणं किम्? लक्ष्यस्य इतरभेदसाधने शब्दविशेषवाच्यत्वसाधने वा हेतुतया उपयुज्यते। लक्षणस्य किं प्रयोजनम्? इतरभेदसाधने व्यवहारो वा दक्षणस्य व्यावृत्तिर्व्यवहारो वा दक्षणस्य प्रयोजनम्। एकौ च व्यभिचारवारकमेव विशेषणं निवेश्यं नान्यदिति नैयायिकानां मर्यादा। जी व्यभिचारः निवार्यते येन विशेषणेन स एव विशेषणः स एव विशेषणं निवेश्यम् अन्यत् नहि इति नैयायिकानां मर्यादा। तो कथमिह लक्ष्याकार विपरीताकार शंका व्यवच्छेद प्रयोजनं विशेषणं लक्ष्यते। जी विशेषणं लक्षणे निवेश्यते। जी उच्यते हेतौ व्याप्तिग्रहोपैकं विशेषणं निवेश्यमिति नियमः। हेतुविशेषणानां व्याप्यतावच्छेदक घटकतयोपयोगात् न तु व्यभिचारवारकमेव विशेषणं निवेश्यमिति नियमः। तथा सति परिभाषामात्रत्वापत्तेः रूपादिषु पञ्चसु मध्ये रूपस्यैव व्यञ्जकद्रव्यत्वादिहेतौ
मध्यान्तविशेषणस्य व्यभिचारवारकत्वेऽपि अप्रसिद्धिवारकतया तत्सम्पादितप्रसिद्धिकहेतुनिष्ठव्याप्तिग्रहौपैकतामात्रेण सार्थकत्वाभ्युपगमाच्च न च मनसि व्यभिचारवारणार्थस्यावधारणस्य मध्यान्तविशेषणं विना स्वरूपालाभेन व्यभिचारवारणशक्त्या तदपि विशेषणं तल्लाभसम्पादनद्वारा व्यभिचारवारणप्रयोजनकम् एव इति वाच्यम्। व्यभिचार प्रयोजनकम् एव इति वाक्यविन्नवाच्यं। जी, स्वरूपात् स्वरूपलाभत् स्वरूपालाभो हि अवधारणस्य हेतुप्रसिद्ध्यापादकतैव नान्यथा तथात्वेऽपि तस्य व्यभिचारवारणशक्तिर्न हीयते। न हि हेतुप्रसिद्ध्यापादकतैव नान्यथा तथात्वेऽपि तस्य व्यभिचारवारणशक्तिर्न हीयते। न हि हेतुप्रसिद्ध्यापादकं विशेषणं साध्याभाववती स्वमंशिष्टहेतुत्व अनुसंधानं न निरुणद्धि किन्तु निरुणद्धि एव। जी, न हि हेत्वप्रसिद्ध्यापादकं विशेषणं साध्याभाववती स्वं हेतुत्व अनुसंधानं न निरुणद्धि किन्तु स्वविशिष्टहेतुसंधानं हेतुत्व सविशिष्टहेतु अनुसंधानं निरुणद्धि एव। ननु जी, ननु रूपादिषु इत्यादि हेतुः अयम् अर्थः। रूपेतर विशेषणगुणा व्यंजकत्वे सति रूपव्यंजकत्वाद् इति। तथा च सत्यन्तं मनसि व्यभिचारवारकं न अत्र किंचित् अप्रसिद्धवारकम् इति चेन्न यथाश्रुतहेतौ अपि प्रसिद्धवारकतया व्याप्तिग्रहोपैकत्वेन विशेषणसार्थकत्वसमर्थनसम्भवे समर्थनार्थम् अर्थान्तरकल्पनस्य अयुक्तत्वात् तथा अर्थान्तरकल्पनेऽपि विशेषणगुणविशेषणस्य हेतुप्रसिद्धवारणं विना फलान्तराभावच्च। यदि तु विशेषगुण विशिष्ट प्रतियोगिका भावः तद्विशिष्ट प्रतियोगिका भावाद अन्य इति विशिष्टा भाव घटित हेतुनिष्ठा व्याप्तिग्रहोपैकतया तद्विशेषणं सार्थकम्। प्रतियोगितावच्छेदक प्रकार प्रतियोगी भावस्तद्विशिष्ट ज्ञान मंतरेणाभाव विशेष स्थितेः असंभवात् इति उच्यते। तदा व्याप्तिग्रहोपैकतैव विशेषण सार्थकत्वम् अभ्युपगतम् इति घट्टकुटिप्रभातवृत्तान्तः। घट्टकुट्टप्रभातवृत्तान्तः किम्? न जाने सांसद। एकः टोल टैक्स जानाति? टोल टैक्स किं भवति? जी, तद् जानामि सांसद। टोल टैक्स इति वञ्चयितुं तेन अपरः मार्गः गृहीतः। अच्छा, मार्गे तस्य दिग्भ्रमः जातः, रात्रिपर्यन्तं चक्रायते, श्वः भूते किं प्राप्नोति तत्रैव घण्टकुटी टैक्स। तो एतावता युक्तिः अनेन किं साधितं? विशेषगुणविशिष्ट प्रतियोगिका भावास्तदवशिष्ट प्रतियोगिका भावाद अन्य इति साधितं। तो तत्र एवं शब्दहेतोरुद्भूत विशेषणानुष्ठयित्वे सम्पूर्णं साधयित्वा तदनन्तरम् असौ महानुभावः को प्राप्तः यत्र अस्माभिः घट्टकुटिप्रभातन्यायेन ये प्रतियोगिता अवच्छेदक प्रकारक प्रतियोगी भावः तदविष्ट ज्ञानमंतरेण अभाव विशेषोपस्थितिः असंभवादि उच्येत। ज्ञानमंतरेण विशिष्ट ज्ञानमंतरेण अभाव विशेषोपस्थितिः असंभवात् प्रतियोगिता अवच्छेदक प्रकारक प्रतियोगी भावः इति उच्येत चेत् तदा व्याप्तिग्रह उपायिकतया तया एव तदा ग्रहोपायिकतया एव विशेषण सार्थकत्वम् अभ्युपगतम्।
विशेषणस्य व्याप्तिग्रहोपायिकतया विशेषणसार्थकत्वम् अभ्युपगतं घट्टकुट्टिप्रभातवृत्तान्तः। तत्र पुरा यतेन अनेन यत् आशङ्कितम् उस आशङ्कायाः उपोद्बलकत्वेन नानाविधा युक्तयः प्रस्तुताः, तो आपाततः सः घट्टकुटिप्रभातवृत्तान्तेन तत्रैव प्राप्तः। एतेन रसाव्यञ्जकत्वे सति रूपव्यञ्जकत्वादिति तस्य हेतुर् अर्थ इति शंका निरस्ता। जी। रसव्यंजकी ये को आसीत् रूपव्यञ्जकत्वात् ननु रूपादिषु इत्यादि हेतुरयमर्थः रूपेतर विशेष गुण अव्यञ्जकत्वे सति रूपव्यञ्जकत्वात्। रूपव्यञ्जकत्वे रसव्यञ्जकत्वे सति रूपव्यञ्जकत्वात् इति तस्य हेतुरर्थ इत्यभिशङ्का निरस्ता। तत्रापि रसविशेषणस्य हेतुप्रसिद्धिसम्पादनेन अचये अस्य मन्ये यस्य घट्टकुटिप्रभातन्यायस्य इतः आरम्भः भवति। जी। रूपादिषु इत्यादि हेतोरयमर्थः इतः। जी। न हि हेतु प्रसिद्ध्यापादनं विशेषणं साध्याभाववती स्वविशिष्ट हेतु साधनं न निरुणद्धि किन्तु रुणद्धेव। अत्र या शंका भवति हेतु अप्रसिद्ध्यापादक विशेषणस्य विशेषणं विशिष्ट हेतु साधनं साध्याभाववती स्वं विशिष्ट हेतु साधनं न निरुणद्धि। अत्र शंका यत् कृतम् आसीत् ननु रूपादिषु इत्यादि हेतोरयमर्थः रूपेतर विशेषण गुणा व्यंजकत्वे सति रूप व्यंजकत्वात्। रूप व्यंजकत्वं रसादि व्यतिरेकेण एतेन रस अव्यंजकत्वे सति रूप व्यंजकत्वादिति तस्य हेतोरर्थ इत्यभिशंका निरस्ता। तत्रापि रस विशेषणस्य हेतु प्रसिद्धि संपादनेन हेतुशरीर विनिविष्ट विशिष्टाभावोपस्थित संपादनेन वा व्याप्तिग्रहोपयुक्ततया एव सार्थकत्वस्य समर्थनीयत्वात्। जी। एवं शब्देतरोद्भूत विशेष गुण अनाश्रयत्वे विशेष गुणानाश्रयत्वे सति ज्ञान कारणं मनस्संयोगाश्रयत्वम् इंद्रियत्वम् इति लक्षणे। ज्ञान कारण मनस्संयोगाश्रयत्वम् इंद्रियत्वम् इति लक्षणे भागसिद्धिवारकं शब्देतर विशेषणं विशिष्टाभाव घटिक हेतुनिष्ठ व्याप्तिग्रहोपैकतया वा श्रोत्रवृत्ति मनस्संयोग रूप हेतुनिष्ठ व्याप्तिग्रहोपायिकतया वा सार्थकं नैयायिकैः अन्यीकृतम् इत्यादि भूयान् अस्य विषयः। एवं हेतु विशेषणानां व्याप्तिग्रहोपैकतया साफल्ये स्थिते कति एतदधिकरण व्युत्पादयिष्यमाणन्यायतः शिवैकान्तिकेन ब्रह्मलक्षणेन हेतुना शिवस्य पूर्वोक्तरीत्या निर्दिशय बृहत्वरूपे ब्रह्मत्वे कर्तृवृत्तिनिमित्तक ब्रह्मशब्दवाच्ये वा साधनीये यदि जन्मकारणत्वमात्रं तत्र हेतुः क्रियेत तदा जन्मकारणत्वस्य स्थित्यादि उपयोगिज्ञानक्रियाशक्तिप्रयोजकत्वाभावात् स्थित्यादि कारणभूत ईश्वरान्तर सद्भावशंका निवर्तकत्वाभावात् च ततो निर्दिशय ब्रह्मत्वादिकं न सिद्ध्येत। तो इताग्रे ये तत्सिद्धि अनुकूल व्याप्ति विरोधी तत्सिद्धि स्थित्यादि स्थिति अनुकूल व्याप्ति विरोधी अप्रयोजकत्वात् प्रयोजकत्वादि शंका निरासेन तथा भूत व्याप्ति ग्रहोपयोगितया जन्मादि समुदायस्य लक्षणीकरणम् इति न कस्यापि वैयर्थ्या शंकावकाशः। ताग्रेष्वः अध्येष्यामः। एवं जन्ममात्रस्य लक्षणीकरणे निर्दिशय ब्रह्मत्वरूपलक्षाकारो न सिद्ध्येत अपरितोषादेव अस्य हिरण्यगर्भस्य वा यतो वा इति जन्मादीनां प्राक्सूत्रविभागो दर्शितः। यद्यपि एवं भवति किन्तु तथापि तत्र ब्रह्मत्वम् अनिर्दिशयत्वम् अनयोः सिद्धिर्न भवति। अतएव अस्मिन्नेव सूत्रे एकस्मिन्नेव जन्मादि इत्यस्मिन् सूत्रे एव पंचकृत्यानां
अवजनेनैव तत्र किं भवति वाक्यशेषत्वेन पञ्चकृत्यानाम् एव तत्र समावेशः स्यात् इति अप्पय्यदीक्षितमहाभागस्य अभिप्रायः। जी ओम नमोऽहं पदार्थाय लोकानां शुद्धि हेतवे चिदानंद रूप रूपाय शिवाय परमात्मने ओम नमः शिवाय शिवाय गुरवे ओम नमः शिवाय सततम सततम पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्था भव। चल नारायण। सिंधु